देवाय। अथ चतुर्थोऽध्यायः। व्यास उवाच इति ब्रुवाणं संस्तूय मुनीनां दीर्घशत्रुणां वृद्धकुलपतिसूतं ब्रह्मविच्च शौनको ब्रवीत्। सूत महाभागवदनो वदतां वद कथां भागवतीं पुण्यां यदाह भगवान् शुक कस्मिन् युगे प्रवर्ततेयं स्थाने वा केन हेतुना कुतः संचोदिता कृष्ण कृतवान् संहिता मुनि तस्य पुत्रो महायोगी समुद्रं निर्विकल्पकः एकान्तमतिर्भ्रून् निद्रो गूढो मूढ इवे यते दृष्ट्वानुयान्तं ऋषिम् आत्मजं पयन्नग्नं तेभ्यो ह्रिया परीद धुर्नसुतस्य चित्रं तद्वीक्षय पृच्छति मुनौ जगदोस्तवास्ति स्त्री पुंभिदा न तु सुतश्च विविक्तदृष्टे कथं वा लक्षितः पौरे सम्प्राप्तः कुरुजाङ्घ्लान् उन्मत्तमूकजड जडवद् विचरन् गजः साहये कथं वा पाण्डवे यस्य राजर्षे मुनिना सह संवादः सम्भूततात यत्रेषा सात्वती श्रुतिः सैगो दोहन्नमात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभाग स्थिति कुर्वंस्तदाश्रमम् अभिमन्युसुतं सूतप्राहुर्भागवं भागवतोत्तमम् तस्य जन्म महाश्चर्यं कर्माणि च गृहिणीनः शैशम्राटकस्य वा हेतो पाण्डूनां मानवर्धनं प्रायोपविष्टो गङ्गायां नाद्रत्याधिराट्श्रियं नमन्ति यत्पादनिकेतमना निकेतमात्मनः शिवाय हानिय धनानि शत्रवः कथं शबीरः श्रियमङ्गदुस्तजां युवेश तोतस्रष्टुमहोषः शुभिः शिवाय लोकस्य भवाय भूतये स उत्तमश्लोकपरायणा जना जीवन्ति नात्म अर्थमशोपयाश्रयम् मुमोच निर्विद्य कुतः कलेवरं तत्सर्वं न समाचच्छव पृष्टो यदि किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत् छान्दसात् सूत उवाच द्वापरे शम्नु प्राप्ते तृतीये युगपर्यये जाते पराशराद्योगी वासव्यां कलयाहवे स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचि विविक्तदेशासीनोदिते रविमण्डले परावरज्ञ षर्षिकालेन व्यक्तरहंसा युगधर्म व्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भवानां शक्तिह्रासं च तत्कृतम् एष श्रद्धानाम्नि सत्त्वान् दुर्मेधान् हृषितायुष दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यद् दध्यौ हितं मोघद्रक्। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। चातुहोत्रं कर्म शुद्धं प्रजानां वीक्ष्य वैदिकं व्यदधाद् यज्ञसंत तयै वेदमेकं चतुर्विधं ऋग्यजुषामाथर्वाख्या वेदाश्चत्वारोद्धृता इतिहास पुराणं च पंचमो वेदोच्यते तत्र ऋग्वेदधरपैलसामगो जैमिनी कवि वैशंपायन एवेको निष्णातो यजुषामुत
अथर्वाङ्गे शामासीत् सुमन्तो दारुणौ मुनि इतिहास पुराणानां पितामहो महर्षणा तयेत् ऋषियो वेदं स्वं स्वं व्यासनन्देकधा शिष्यैः प्रशिष्यैस्तच्छिष्यैर्वेदास्ते शाखिनो भवन् तैव वेदा दुर्मेधे धार्यन्ते पुरुषे यथा एवं चकार भगवान व्यास कृपणवत्सला स्त्रीशूद्र द्विजबन्धूनां त्रयीन श्रुतिगोचरा कर्मश्रिये श्रेयसी मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसी द्विजा। ओम नमो भगवते वासुदेवाय सर्वात्मकेनापि यदा नातोष्यत् धृत्यं तथा नाति प्रसीद दध्य सरस्वत्यास्तटे शुचौ वितर्कयन् विविक्तस्थ इदं प्रोवाच धर्मवृत धृतव्रतेन हि मया छन्दांसि गुरुवोऽग्नयः मानिता निर्वयलीकेन गृहीतं चानुशासनं भारतव्योपदेशेन हियाम्नायार्थश्च दर्शितः दृश्यते यत् धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि बत मे देहयो हे आत्मा चैव आत्मना विभु असंपन्न इवा भाति ब्रह्मवर्चस्य सत्तम किं वा भागवता धर्मान प्रायेण निरूपिता प्रिया परमहंसानां तैव ह्यच्युतप्रिया तस्यैवं खिलम् आत्मानं मन्यमानस्य खिद्यता कृष्णस्य नारदोऽभ्यागादाश्रमं उदाहृतं तं भिज्ञाय सहसा प्रत्युत्थायागतं मुनि पूजयामास विधि वन्दारदं सुपूजितम्। ओम इति श्रीमद्भागवते महापुराणे पारमहंस्यायां संहितायां प्रथम स्कन्धे नैमिषोपाख्याने चतुर्थोऽध्यायः अथ पंचमोऽध्यायः। श्रीमद्भागवते प्रथम स्कन्धे पंचमोऽध्यायः। मूल पाठ। ओम नमो भगवते वासुदेवाय श्रीकृष्णार्पणमस्तु। सूत उवाच अथ तं सुखमासीनोपासीनं बृहच्छ्वा देवशी प्राह विप्रसीं वीणापाणि विस्मयन्निवा नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीरात्मा मानस एव वा जिज्ञासितं सुसम्पन्नमपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वात् परिगृहीतं जिज्ञासितं भीतं च यत् तद् ब्रह्म सनातनम् अथापि शोचस्यात्मानं कृतार्थैव प्रभो व्यास उवाच असत्येव मे सर्वमिदं त्योक्तं तथापि नात्मा परितुष्यते मे तन्मूलं व्यक्तं गाढबोधं पृच्छामहि भवात्मभूतं शिवै भवान् वेद समस्तगुह्यमुपासितो यत् पुरुषः पुराण परावरेशो मनस्यैव विश्वं सृजत्यवत्याति गुणैर्सङ्ग त्वं पर्यटन्नृकैव लोकिमन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्माणि धर्मतो स्नातस्य मेनुन्यूनमलं विच्छवर श्रीनारद उवाच भवतानुदितप्रायं यशो भगवतो मलं येनेवासो न तुष्येत मन्ये तद्दर्शनमखिलम् यथा धर्माद्यश्चार्था मुनिवर्यानुचराः
कीर्तिता। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। तथा वासुदेवस्य महिमा हि अनुवर्णिता ने यद वै वचरे यद वचश्चित् पदम हरेर यशो जगत पवित्रम गणित कहिचित् तद्वायशं तीर्थम मुशन्ति मानसान यत् हंसा निर्मन्त्यु शिक्षया तद्वाग् विसर्गो जन्ताग् विप्लवो यस्मिन् प्रतिश्लोकं बद्धवात्यपि नामान्यन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवा नैष्कर्म्यम् अप्यच्युत भावर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वद् भद्रमीश्वरेण चार्पितं कर्म यदप्यकारणम् अथो महाभाग भवान् मोघ दृक् शुचिर्वा सत्यगतो धृतव्रतः उरुक्रमस्याखिल बन्धमुक्तये समाधीनानुस्मर तद्विचेष्टितं ततोऽन्यथा किञ्चन यद् विवक्षत पृथग् दृशस्तत् कृतरूप नामभिः न कुत्रचित् क्वापि न दुष स्थिता मतिर्लभेत वाता हत नो विवास्पदं जुगुप्सितं धर्मकृते अनुशासतः स्वभाव रक्तस्य महान् व्यतिक्रम यद्वाक्यतो धर्म इति तदा स्थितो न मन्यते तस्य निवारणं जन विच्छणो अस्यार्हति वेदितुं विभो अनन्तपारस्य निवृत्ति तः सुखं विवर्तमानस्य गुणेरा न आत्मनस्ततो भवान् दर्शय चेष्टितं विभो त्यक्त्वा स्वधर्मं चरणाम्बुजं हरे भजन् पक्वोऽथ पतेत् ततो यदि यत् क्वे वा भद्रं धूदं मुष्य किं वो वार्थाप्तो भजतां स्वधर्मतः तस्यैव हेतोः प्रीयते कोविदो न लभ्यते यद् ब्रह्मा भ्रमतामुपर्यधः तल्लभ्यते दुःख वदन्यत सुखं कालेन सर्वत्र गभीर ब्रह्मसा नैवै जनो जातु कथं च नाव्रजेन् मुकुन्द सेव्यन् वदङ्ग संश्रितम् स्मरन् मुकुन्दान् घिर्यूयुपगूहनं पुनः विर्हातुमिच्छेन वशग्राहो यतः इदं हि विश्वं भगवानिवेतरो यतो जगत् स्थान निरोध संभवा तद्धि स्वयं वेद भवान् तथापि वै द्वादशमात्रं भवतः प्रदर्शितं त्वमात्मा त्वमात्मनात्मानं वेद्यम् ओघृदक परस्य पुंसः परमात्मनः कलामजं प्रजातं जगतः शिवायत महानुभावाभ्युदयो धियतामिदं हि पुंसस्तपसः श्रुतस्य वा स्विष्टस्य सुक्तस्य च बुद्धिदत्तयो अविच्युतो अर्थ कविभिः निरूपितो यदुत्तम श्लोक गुणानुवर्णनम् अहं पुरातीत भवे भवं मुने दास्यास्तु कस्याश्चवन वेद वादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावशी निर्विवीक्षतां ते मय्यपेता खिलचापलेर्भके दान्ते धृत की क्रीडन के अनुवर्तिनी चक्रुह कृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयो अल्पभाषिणी उच्छिष्ट लेपाननुमोदितो द्विजे सैकृतस्म भुञ्जे यत्पास्त किल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसा
धर्म एवात्मरुचि प्रजायते तत्त्वान्वहं कृष्णकथा प्रगायता मनुगृहेणा शृण्वं मनोहरा। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ता श्रद्धयामेनुपदं शृण्वतु तुय्यश्वस्य ममा भवदरुचि तस्मिंस्तदा लब्धरुचेर्महामुने प्रियश्वस्य ययाहम् एतत् सदसत्त्व स्वयं मायया सत्स्वमायया पश्येमैवं ब्रह्मणि कल्पितं परेत्थं शरत् ऋषिकावतु हरे। विष्णवतो मेनुष्वं यशोमलं सङ्कीर्तयमानं मुनिभिर्महात्मभिः भक्तिः प्रवृत्ता आत्मरजस्तमोपहा तस्यैवं मेनुरक्तस्य प्रसीतस्य तेन सह श्रद्धानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत्तात् साक्षात् भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सला येनैवाहं भगवतो वासुदेवस्य वेधसे मायानुभावं विदं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मस्तापत्य चिकीर्षितम् यदीश्वरे भगवती कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानां जायते येन सुव्रत तदेव हियामयं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रियायोगा सर्वे संसति हेतवः त एवात्मविनाशाय कल्पन्ते कल्पिता परे यदत्र क्रियते कर्म भगवत् परितोषणं ज्ञानं यतद्धीनं हि भक्तियोगसमन्वितं कुर्वाण यत् कर्मणि भगवच्छेच्छयास्कृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नायानिरुद्धाय नमः संकर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिकं यजते यज्ञपुरुषं स सम्यग्दर्शनः पुमान् इमं स्वनिगमं ब्रह्मन्नवेत्य मदनुष्ठितम् अदान्मे ज्ञानम् ऐश्वर्यं स्वस्मिन् भावं च केशव त्वमप्यदभ्रश्रुतं विभो समाप्यते येन विदां विभूषितम् आख्याहि दुःखे मुहुर्जितात्मनः संक्लेशनिर्वाणमुशन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे व्यासनारदो संवादे पंचमोऽध्यायः। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्यायः। सूत उवाच ओम नमो भगवते वासुदेवाय।